वृषस्कन्धसमारोढम् उमादेहार्थधारिणम् अमृतेनाकृतम् शान्तम् दिव्यभोगसमन्वितम् दिग्देवतासमायुक्तम् सुरासुरनमस्कृतम् नित्यम् च शाश्वतम् शुद्धम् ध्रुवमक्षरमव्ययम् सर्वव्यापिनमीशानम् रुद्रम् मे विश्वरूपिणम् एवम् ध्यात्वा द्विजः सम्यक् ततो यजनमारभेत्। अथातो रुद्रस्नानार्चनाभिषेकविधिम् व्याख्यास्यामः। आदित एव तीर्थे स्नात्वा मुदेत्य शुचिः रजतो ब्रह्मचारी शुक्रवासादेवाभिमुखस्थित्वा आत्मनि देवता स्थापयेत्। प्रजनने ब्रह्मा तिष्ठतु, पादयोर्विष्णुस्तिष्ठतु, हस्तयोर्हरस्तिष्ठतु, बाह्वोरिन्द्रस्तिष्ठतु, जठरे अग्निस्तिष्ठतु, हृदये शिवस्तिष्ठतु, कण्ठे वसवस्तिष्ठन्तु, वक्त्रे सरस्वती तिष्ठतु, नासिकयोर्वायुस्तिष्ठतु, नयनयोश्चन्द्रादित्यो तिष्ठेताम्, कर्णयोरश्विनौ तिष्ठेताम्, ललाटे रुद्रास्तिष्ठन्तु, मूर्ध्नादित्यास्तिष्ठन्तु, शिरसि महादेवस्तिष्ठतु, शिखायाम् वामदेवस्तिष्ठतु, पृष्ठे पिनाकी तिष्ठतु, उरजः शूली तिष्ठतु, पार्श्वयो शिवा शङ्करो तिष्ठेताम्, सर्वतो वायुस्तिष्ठतु, ततो बहिः सर्वतोऽग्निज्वालामाला परिवृतस्तिष्ठतु, सर्वेष्वङ्गेषु सर्वा देवता यथास्थानम् तिष्ठन्तु, मागुम् रक्षन्तु। ॐ अग्निर्मे वाचिश्रितः वाहृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि वायुर्मे प्राणे श्रितः प्राणो हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि सूर्यो मे चक्षुषि श्रितः चक्षुर्हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि चन्द्रमा मे मनसि श्रितः मनोहृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि दिशो मे श्रोत्रे श्रिताः श्रोत्रगुम् हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि आपो मे रेतसि श्रिताः रेतो हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि पृथिवी मे शरीरे श्रिताः शरीरगुम् हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि ओषधि वनस्पतयो मे लोमसु श्रिताः लोमानि हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि इन्द्रो मे मणे श्रितः मदगुम् हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि पर्जन्यो मे मूर्ध्नि श्रितः मूर्धा हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि ईशानो मे मन्यो श्रितः मन्युर्हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि आत्मा आत्मनि श्रितः आत्मा हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि पुनर्म आत्मा पुनरायुरागात् पुनः प्राणः पुनराकूतमागात् वैश्वानरो रश्मिभिर्वावृधानः अन्तर्तिष्ठत्वमृतस्य गोपाः। ॐ अस्य श्रीरुद्राध्याय प्रश्नमहामन्त्रस्य अघोर ऋषिः अनुष्टुप्छन्दः सङ्कर्षणमोद्यस्वरूपो योऽसावादित्यः परमपुरुषस्य एष रुद्रो देवता। नमः शिवायेति बीजम् शिवधरायेति शक्तिः महादेवायेति कीलकम् श्रीसाम्बसदाशिवप्रसादसिद्ध्यर्थे जपे विनियोगः। ॐ अग्निहोत्रात्मने अङ्गुष्ठाभ्याम् नमः। दर्शपूर्णमासात्मने तर्जनेभ्याम् नमः। चातुर्मास्यात्मने मध्यमाभ्याम् नमः। निरोधपशुबन्धात्मने अनामिकाभ्याम् नमः। ज्योतिष्ठोमात्मने कनिष्ठिकाभ्याम् नमः। सर्वकृत्वात्मने करतलकरपृष्ठाभ्याम् नमः। अग्निहोत्रात्मने हृदयाय नमः। दर्शपूर्णमासात्मने शिरसे स्वाहा। चातुर्मास्यात्मने शिखायै वषट्। निरोधपशुबन्धात्मने कवचाय हुम्। ज्योतिष्ठोमात्मने नेत्रत्रयाय भूषट्। सर्वकृत्वात्मने अस्त्राय फट्। भूर्भुवस्सुवरोमिति बन्धः। ध्यानम् आपातालनभस्थलान्तभुवनब्रह्माण्डमाविस्फुरज्योतिष्पाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः हस्तोकाप्लुतमेकमेशमनिशम् रुद्रानपाकान्यबन्धायेति विप्रो विरिञ्जेत् शिवम् पीठम् यस्य धरित्रे जनधरकलशम् लिङ्गमाकाशमूर्तिम् नक्षत्रम् पुष्पमाल्यम् गहनकुसुमम् चन्द्रमन्यज्ञनेत्रम् कुक्षिस्तप्तसमुद्रम् हिमगिरिशयनम् सप्तपादालपादम् वेदम् वज्रम् षडङ्गम् दशदिवसनम् दिव्यलिङ्गम् नमामि। ब्रह्माण्डौ व्याप्तदेहाभसितहिमरुजा भासमाना भुजङ्गैः कण्ठे कालाकमन्ना कलितशशिकला दण्डकोदण्डहस्ताः रक्षारुद्राक्षमाला प्रकटितविभवा शाम्भवा मूर्तिभेदा रुद्रा श्रीरुद्रसूक्तप्रकटितविभवा न प्रयच्छन्तु सौख्यम्। गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आनशृण्वन्नोदिभिः सेदसादनम्। ॐ महागणपतये नमः। ॐ शंसमे मयश्च मे प्रियञ्च मे न कामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वश्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सोश्च मे प्रसोश्च मे धीरञ्च मे वयश्च मरुतञ्च मे मृतञ्च मे यक्ष्मञ्च मे रामयश्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे न मित्रञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे सूषा च मे सुदिनञ्च मे। ॐ शान्तिः शान्तिः शान्तिः। ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यवहुतोदयिषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। यादयिषुः शिवतमा शिवम् बभूवते धनुः। शिवा शव्यायातपदया नो रुद्रमृडया। या ते रुद्रशिवा तनोरघोरापापकाशिनी। तया नस्तनुवासन्दमया गिरिषन्दाभिचाकशीः। यामिषङ्गिरिषन्धमस्ते विभर्षस्तवे। शिवाङ्गे प्रदाम् गुरुमायुगम् चेः पुरुषम् जगत्। शिवे वचसा त्वा गिरिसाच्छावदामसि। यथा नः सर्वमिज्जगदयक्ष्मगुम् सुमनास। अध्यवोचदधिवक्ता प्रथमो देवाभिषक्। अनेकश्च सर्वान् जम्भयन् सर्वास्तयानुधान्यः। असौर्यस्ताम्रो अरुणबुधबभ्रस्वमङ्गलः। ये क्षेमागम् रुद्राभितो दिक्षुश्रिताः सहस्रशो वै साम्भेदयीमहे। असौ योपसर्पति नीलग्रीवो विलोहितः उदैनम् गोपादृशन्नदृशन्नदार्यः उदैनम् विश्वा भूतानि सदृष्टो विनयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानोऽहन्येभ्यो करन्नमः प्रबलमन्यधन्वनस्तमभयोरात्मयोज्या यास्तते हस्तैषवः पराता भगवो वप भवतश्च धनस्त्वगुं सहस्राक्षसते सुधे विशेषशल्यानामुखा शिवो नः सुमना भव विद्यन्धनः कपद्यनो विशल्यो मानवागुम्भुत अनेशन्नश्चेतव आभुरस्य निषङ्गतिः या ते हेतर्मेधत्तमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज नमस्ते अस्त्वायुधायानातदाय धृष्णवे उभाभ्यामुदते नमो बाहुभ्यान्तपधन्वने परिते धन्वनो हेजनस्मान् प्रणक्तु विश्वतः अथो यदि सुहृस्तवारे अस्मन्निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्ये दिशान्तपतये नमो नमो वृक्षेभ्यो हरिकेभ्यः पशूनां पतये नमो नमः सस्मिञ्जराय त्रिषेमदेवसेनां पतये नमो नमो वक्राय व्याधिनेन्नानां पतये नमो नमो हरिकेलायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्ये जगतां पतये नमो नमो रुद्राय तथा विनेक्षेत्राणां पतये नमो नमः सूताय हन्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः पुष्टेभ्योषाय क्रन्दयते पत्येनां पतये नमो नमः कृत्स्नवेदाय धावते सत्त्वनां पतये नमः। नमः सहमानाय निर्व्याधिनः व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिने सेनानां पतये नमो नमो निषङ्गिनयुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निषेधते परिधरायारण्यानां पतये नमो नमः श्रीकाव्यभ्यो जिभागं सद्भ्यो मुष्णतां पतये नमो नमो गिरद्भ्यो नक्तञ्जरभ्यः प्रकृन्दानां पतये नमो नमः पुष्णेशिने गिरिधराय कुडुञ्जानां पतये नमो नमः युषमद्भ्यो धन्वादिभ्यश्च वो नमो नमः आवन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो सृजभ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वभद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धामभ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः। नमः व्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नमः पुटनाभ्यस्त्रिगुम्भजेभ्यश्च वो नमो नमो वृक्षेभ्यो वृक्षपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो ऋषिभ्यो ऋषेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः। श्रोतृभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमश्चक्षद्वारकारेभ्यश्च वो नमो नमः कुणालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्ठेभ्यो निरालेभ्यश्च वो नमो नमः इषवृद्धो धन्वकृद्भ्यश्च वो नमो नमो मृगयभ्यः शनिभ्यश्च वो नमो नमः श्वभ्यः श्वपरिभ्यश्च वो नमः। नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शुचिकण्ठाय च नमः कपर्दिने च व्युप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिबिभिष्ठाय च नमो मेभृत्तमाय चेरुमदे च नमो ह्रस्वाय च वामनाय च नमो बृहदे च बर्हीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आदवेदाजिराय च नमः शीघ्रियाय च शीघ्राय च नमः ऊर्ध्वाय चावस्वन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरदाय च नमो मध्यमाय चापकल्पाय च नमो जघन्याय च बुद्ध्ययाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः पूर्वज्याय च कल्याय च नमः श्लोक्याय चावधान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चासुरथाय च नमः शूराय चावभिन्दते च नमो वर्मिणे च वरोषिणे च नमो बिल्विणे च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृगाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे च ऋधिमते च नमस्तीक्ष्णे च वेदायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः कात्याय च नेत्याय च नमः सूत्याय च सदस्याय च नमो नाट्याय च वैशन्ताय च नमः कोप्याय चाभद्राय च नमो वश्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः शीघ्रियाय च तप्याय च नमो वाद्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः साम्राय चारुणाय च नमः शङ्खाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयते च नमो वृक्षेभ्यो हरिकेलेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेत्याय च कौल्याय च नमः पार्याय च पार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आराध्याय च आराध्याय च नमः शस्याय च फेन्याय च नमः शिखत्याय च प्रभात्याय च नमः जगन्याय च प्रपथ्याय च नमः किगुंसिनाय च क्षयनाय च नमः कपर्दिने च पुनस्तये च नमो गोष्ठ्याय च गृह्याय च नमः तल्प्याय च गेह्याय च नमः कात्याय च कक्परेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पादं भव्याय च रजस्याय च नमः शुष्याय च हरित्याय च नमो लोक्याय च लभ्याय च नमः भूम्याय च सोम्याय च नमः पर्याय च वर्णसत्याय च नमो बगुरमाणाय च विघ्नते च नमः आक्षितते च प्रक्षितते च नमो वक्षितिकेभ्यो देवानागुं हृदयेभ्यो नमो विच्छिन्नकेभ्यो नमो विचिन्नकेभ्यो नमः आनिर्हरेभ्यो नमः आमीभक्तेभ्यः अन्धसस्पते दरिद्रन्नीललोहिता येषाम् पुरुषाणामेषाम् पशूनाम् माभेर्मारोपो येषाम् किञ्चनाममत् या ते रुद्रशिवा तनोः शिवा विश्वाह भेदति शिवा रुद्रस्य भेदति तया नो मृडदेवते इमागम् रुद्राय नमसे कवर्दिने श्रयद्वीराय प्रभरामहे मतिम् यथा नः शमसद्विपदे चतुष्पदे विश्वम् पुष्टम् ग्रामे अस्मिन्ननातुरम्। मृणारोधनोमयस्पधिक्षयत्तीराय नमः विधेमते यच्छन्दयो समनुरायते पिता तस्यामतवरुद्धप्रणीतौ मानो महान्तमुदमानो अध्वगम् मानवुक्षन्तमुदमानवुक्षितम् मानोदधे पितरम् मोदमातरम् प्रियामानस्तनुवोरुद्रवीर्यः मानस्तोकेतनये मान आयुषि मानो गोषु मानो अश्वेतुरीर्यः वीरान्मानो रुद्रभाविनोपधेत युष्मन्तो नमसा विधेमते आराध्ये गोर्भमुदपूर्वघ्ने क्षयत्तीराय सुम्नमस्मे ते अस्तु रक्षाजनो अधिजदेव प्रोह्यताजनः शर्म यच्छत्विवर्हा सुभिश्रुतङ्गत्प्रसरय्यमानम् मृगन्न भीममुपहत्नुमुग्रम् मृणाचरित्रे रुद्रस्तमानो अन्यन्ते अस्मन्निवमन्तु सेनाः परिणो रुद्रस्य हेतर्वृणक्तु परिद्वेषस्य दुर्मतिरथायोः अवस्थिनामघवद्भ्यस्तनुश्रमेभ्यस्तोपायतनयाय मृळ वीभृष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधम् निधाय कृत्यम् वधानाचरपिनाकम् विप्रदातिः वीरविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रकुम्भेदयोजमस्मन्निवपन्तु ताः सहस्रादिसहस्रधाबाहुवोत्तरहेतयः तासामेधानो भगवत्पराजीनामुखाकृधि सहस्राणि सहस्रशो ये रुद्रादिभूम्याः तेषागुम् सहस्रयोजने वधन्वानि तन्मसि अस्मिन्महत्यर्नवेऽन्तरिक्षे भवाधि नीलग्रीवा श्रीकण्ठाः सर्वादहक्षमाचराः नीलग्रीवा श्रीकण्ठादिवगुम् रुद्रा उपस्थिताः ये वृक्षेषु तस्मिञ्जना नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासक्तपत्तिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथाम् प्रतिरक्षय ऐलवृथायव्युधः ये तीर्थानि प्रचलन्ति श्रुतावन्दानि सङ्गिनः ये एतावन्तश्च भूयागुंसस्तदिशो रुद्राविधस्थिरे तेषागुं सहस्रयोजनेन धन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये दिवि येषामन्नं पातो वर्णमिषमस्तेभ्यो दश प्राचे दश दक्षिणा दश प्रतीचे दशोदीचे दशोद्भास्तेभ्यो नमस्ते नो मृडयन्तु तेयं विष्णो यश्च नो द्वेष्टितं वोढम्भे ददामि प्रियम्बके यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमावृतात् यो रुद्रो अग्नौ यो अप्सु यवोषधीशयो रुद्रो विश्वाभुवनार्येष तस्मै रुद्राय नमो अस्तु तमस्तु हि यस्विषस्सु धन्वायो विश्वस्य क्षेतिभेषजस्य इक्ष्वामहेतौ मनसाय रुद्रं नमो भृत्येवमसुरन्दुरस्य अयम् मे हस्तो भगवानयम् मे भगवत्तरः अयम् मे विश्वभेदयोयगुं एके सहस्रमयुधम् पाशामृत्योमत्याय हन्तवे तान्यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा। ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां गञ्जिरति रुद्रो मा विश्वान्तकः तेनान्येनाप्यायस्व। ॐ शान्तिः शान्तिः शान्तिः। अग्नाविष्णो सजोषसे माबध्नन्तु वाङ्गिरः युम्नेवाजभिरागतम् वाजश्च मे प्रथमश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे धेयश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे। श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुरश्च मे प्राणश्च मे पानश्च मे ध्यानश्च मे सुश्च मे चित्तम् च महाधीनम् च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रम् च मे दक्षश्च मे बलम् च महोदश्च मे सहश्च महायुश्च मे जरा च महात्मा च मे तनूश्च मे जन्म च मे वर्म च मे गानि च मे स्थानि च मे परोगंसि च मे शरीराणि च मे देशम् च महाधिपत्यम् च मे मन्यश्च मे भामश्च मे वश्च मे भश्च मे देवा च मे महिमा च मे भजिमा च मे प्रतिमा च मे भस्मा च मे कारुया च मे वृद्धम् च मे वृद्धिश्च मे सत्यम् च मे श्रद्धा च मे जगच्च मे धनम् च मे वशश्च मे द्विषश्च मे क्रीडा च मे मोदश्च मे जातम् च मे जनिष्यमानम् च मे सूत्रम् च मे सुकृतम् च मे वित्तम् च मे वेद्यम् च मे भूतम् च मे भविष्यश्च मे सुखम् च मे सुपथम् च मरुद्धम् च मरुद्भिश्च मे कृतम् च मे कृतिश्च मे मतिश्च मे सुमतिश्च मे स्वम् च मे मयश्च मे प्रियम् च मे कामश्च मे कामश्च मे सोमनसश्च मे भद्रम् च मे श्रेयश्च मे रस्यश्च मे यशश्च मे भगश्च मे द्रविणम् च मे यन्ता च मे भर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वम् च मे महश्च मे गम्भिश्च मे ज्ञात्रम् च मे सोश्च मे प्रसोश्च मे वीरम् च मे रयश्च मरुतम् च मे मृतम् च मे यक्ष्मम् च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वम् च मे अमित्रम् च मे भयम् च मे सुखम् च मे शयनम् च मे दोषा च मे सुजनम् च मे ऊर्च मे सोहृदा च मे भयश्च मे रसश्च मे घृतम् च मे मधुश्च मे सख्यश्च मे सतेजश्च मे वृद्धिश्च मे वृष्टिश्च मे एत्रम् च महौद्यत्यम् च मे रजिश्च मे रायश्च मे पुष्टम् च मे पुष्टिश्च मे विभुज मे प्रभुज मे बहुज मे भूयश्च मे बोधम् च मे पूर्णधरम् च मे शिविश्च मे भूयवाश्च मे नम् च मे कृश्च मे व्रीहयश्च मे यवाश्च मे माषाश्च मे धियाश्च मे मुद्राश्च मे खल्वाश्च मे गोधूमाश्च मे मधुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे अश्वाश्च मे मृत्तिकाश्च मे गिरयश्च मे पर्वताश्च मे शिखराश्च मे वनस्पतयश्च मे हिरण्यम् च मे यश्च मे शीतम् च मे तपुश्च मे श्यामम् च मे रोहम् च मे अग्निश्च महापश्च मे वीरुधश्च महोषधयश्च मे कृष्णपच्छम् च मे कृष्णपच्छम् च मे ग्राम्याश्च मे पशवारण्याश्च यज्ञेन कल्पन्ताम् वित्तम् च मे विद्धिश्च मे भूतम् च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मेऽर्थश्च मयेमश्च मयितिश्च मे गतिश्च मे अग्निश्च मयिन्द्रश्च मे सोमश्च मयिन्द्रश्च मे सविता च मयिन्द्रश्च मे सरस्वती च मयिन्द्रश्च मे पूषा च मयिन्द्रश्च मे बृहस्पतिश्च मयिन्द्रश्च मे मित्रश्च मयिन्द्रश्च मे वरुणश्च मयिन्द्रश्च मे त्वष्टा च मयिन्द्रश्च मे धाता च मयिन्द्रश्च मे विष्णुश्च मयिन्द्रश्च मे श्विनो च मयिन्द्रश्च मे मरुतश्च मयिन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च मयिन्द्रश्च मेऽन्तरिक्षम् च मयिन्द्रश्च मे द्यौश्च मयिन्द्रश्च मे दिशश्च मयिन्द्रश्च मे मूर्धा च मयिन्द्रश्च मे प्रजापतिश्च मयिन्द्रश्च मे गुंशुश्च मे रश्मिश्च मे गाभ्यश्च मेऽधिपतिश्च महुपागुंशुश्च मे अन्तर्यामश्च महेन्द्रवायवश्च मे वैश्वावरुणश्च महाश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च महाग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मरुद्ग्रहाश्च मे दिग्राह्याश्च महेन्द्र। वैश्वानरश्च मे वैश्वदेवश्च मे मरुत्वदीयाश्च मे माहेन्द्रश्च महादित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे वाग्देवतश्च मे हारिरोधनश्च मे विद्मश्च मे बर्हिश्च मे वेदिश्च मे निष्क्रियाश्च मे श्रुतश्च मे तमसाश्च मे श्यामानश्च मे स्वरवश्च महुपरवाश्च मे भिषवनेत मे द्रोणकलशश्च मे वायव्यानि च मे भूतभृच्च महाधवनीयश्च महाग्नेन्द्रञ्च मे हविर्धानञ्च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे भजदाश्च मे भृदश्च मे स्वदाकारश्च मे अग्निश्च मे धर्मश्च मे कश्च मे सूर्यश्च मे प्राणश्च मे श्रमेणश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मे शक्वरे अङ्गुलयो दिशश्च मे यज्ञेन कल्पन्तां रक्ष मे नाम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मरुतश्च मे व्रतं च मे होरात्रयो बृहद्रसन्तरे च मे यज्ञेन कल्पेता गर्भाश्च मे वत्साश्च मे द्रविश्च मे द्रवी च मे दिव्यमाश्च मे दिव्यौहे च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यमाश्च मे तुर्यौहे च मे पष्ठमाश्च मे पष्ठौहे च मुक्षा च मे वशा च मरुधभश्च मे देहश्च मे धद्वाञ्च।